श्री महाकालककाराद्यष्टोत्तरशतनामस्तोत्रम् कैलासशिखरे रम्ये सुखासेनं जगद्गुरुं प्रणम्य परया भक्त्या पार्वते परिपृच्छति। श्री पार्वत्युवाच त्वत्तः श्रुतं पुरा देवा भैरवस्य महात्मनः नाम्नामष्टोत्तरशतं ककारादिमभीष्टदं गुह्याद्गुह्यतरं गुह्यं सर्वाभीष्टार्थसाधकं तन्मे वदस्व देवेश यद्यहं तव वल्लभा। श्री शिवोवाच लक्षवारसहस्राणि वारितासि पुनः पुनः स्त्रीस्वभावान् महादेवी पुनस्तत्त्वं तु पृच्छसि रहस्यात्ते रहस्यं च गोप्याद्गोप्यं महत्तरं तत्ते वक्ष्यामि देवेशि स्नेहात्तव शुचिस्मिते कूर्चयुग्मं महाकाल प्रचेदेते पदद्वयं लज्जायुग्मं वह्निजाया राजराजेश्वरो महान्। मन्त्रः ह्रूं ह्रूं महाकाल प्रचेद प्रचेद ह्रीं ह्रीं स्वाहा। मंत्रग्रहणमात्रेण भवेत् सत्यं महाकवे गद्यपद्यमयी वाणी गंगा निर्झरणी यथा विनियोगः। ॐ अस्य श्री राजराजेश्वर श्री महाकालककाराद्यष्टोत्तरशतनाममाला मंत्रस्य श्री दक्षिणाकालिका ऋषिः विराट छन्दः श्री महाकाल देवता ह्रूं बीजं ह्रीं शक्ति स्वाहा कीलकं सर्वार्थ साधने पाठे विनियोगः। ऋष्यादि न्यासः श्री दक्षिणाकालिका ऋषये नमः। शिरसि विराट छन्दसे नमः। मुखे श्री महाकाल देवतायै नमः। हृदि ह्रूं बीजाय नमः। गुह्ये ह्रीं शक्तये नमः। पादयोः स्वाहा कीलकाय नमः। नाभौ विनियोगाय नमः। सर्वांगे करन्यासः एवं हृदयादिन्यासः। ॐ ह्रां अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकर पृष्ठाभ्यां नमः। ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ ह्रूं शिखायै वषट्। ॐ ह्रैं कवचाय हुम्। ॐ ह्रौं नेत्रत्रयाय वषट्। ॐ ह्रः अस्त्राय फट्। ध्यानं कोटे कालानलाभाचं चतुर्भुजं त्रिलोचनं श्मशानाष्टकमध्यस्थं मूर्धाष्टकविभूषितं पञ्चप्रेतस्थितं देवं त्रिशूलं डमरुं तथा खड्गं च खर्परं चैव वामदक्षिणयोगतः विश्चतं सुन्दरं देहं श्मशानभस्मभूषितं नानाशवैः क्रीडमानं कालिकाहृदयस्थितं लालयन्तं रतासक्तं घोरचुम्बन तत्परं गृध्रगोमायुसंयुक्तं फेरवेगणसंयुतं जटापटलशोभाढ्यं सर्वशून्यालयस्थितं सर्वशून्यमूर्ढभूषं प्रसन्नवदनं शिवं। स्तोत्रम् ॐ कूं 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 शब्दरतः
क्रूं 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 परायणः कविकण्ठस्थितः कैर्हीं ह्रूं कं कं कविपूर्णदः कपालकज्जलसमः कज्जलप्रियतोषणः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्टः कपालार्घ्यपरायणः कदम्बपुष्पसम्पूज्य कदम्बपुष्पहोमदः कुलप्रियः कुलधरः कुलाधारः कुलेश्वरः कौलव्रतधरः कर्म कामकेलिप्रियः क्रतुः कलहरीं मन्त्रवर्णः कलहरीं स्वरूपिणः कंकालभैरवो देवः कंकालभैरवेश्वरः कादम्बरे पानरतः तथा कादम्बरे कलः करालभैरवानन्दः करालभैरवेश्वरः करालः कलनाधारः कपर्देशवरप्रदः करवीरप्रियप्राणः करवीरप्रपूजनः कलाधारः कालकण्ठः कूटस्थः कूटराशयः करुणः करुणावासः कौतुके कालिकापतिः कठिनः कोमलः कर्णः कृत्तिवाच कलेवरः कलानिधिः कीर्तिनाथः कामेन हृदयङ्गमः कृष्णः काशीपतिः कौलः कुलचूडामणिः कुलः कालाञ्जनसमाकारः कालाञ्जननिवासनः कौपेनधारी कैवर्तः कृतवीर्यः कपिध्वजः कामरूपः कामगतिः कामयोगपरायणः कामसम्मर्दनरतः कामगृहनिवासनः कालिकारमणः कालीनायकः कालिकाप्रियः कालेशः कालिकाकान्तः कल्पद्रुमलतामतः कुलटालापमध्यस्थः कुलटासङ्गतोषितः कुलटाचुम्बनोद्युक्तः कुलटाकुचमर्दनः केरलाचारनिपुणः केरलेन्द्रगृहस्थितः कस्तूरीतिलकानन्दः कस्तूरीतिलकप्रियः कस्तूरी होमसन्तुष्टः कस्तूरी तर्पणोद्यतः कस्तूरी मार्जनोद्युक्तः कस्तूरी कुण्डमज्जनः कामिनी पुष्पनिलयः कामिनी पुष्पभूषणः कामिनी कुण्डसंलग्नः कामिनी कुण्डमध्यकः कामिनी मानसाराध्यः कामिनी मानतोषितः काममञ्जीररणितः कामदेव प्रियातुरः कर्पूरामोदरुचिरः कर्पूरामोदधारणः कर्पूरमालाभरणः कूर्पराणवमध्यगः क्रकसः क्रकसाराध्यः कलापपुष्परूपकः कुशलः कुशलाकर्णे कुक्कुरासङ्गतोषितः कुक्कुरालयमध्यस्थः काश्मीरकरवीरभृत् कूटस्थः क्रूरदृष्टिश्च केशवासक्तमानसः कुम्भेन च विभूषाढ्य कुम्भेन च वधोद्यतः फलश्रुतेः नाम्नामष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारादि जगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्राप्तः त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते यचलां लक्ष्मीं देवानामपि दुर्लभां पूजाकाले जपान्ते च पठनीयं विशेषतः य पठेत् साधकादेशः काले रूपो हि वर्षतः पठित्वा पाठयेद्वापि शृणोते श्रावयेदपि वाचकं तोषयेद्वापि स भवेद्भैरवीतनो पश्चिमाभिमुखं लिङ्गं वृषशून्यं शिवालयं तत्र स्थित्वा पठेन्नाम्नां सर्वकामाप्तये शिवे भौमवारे निशीथे च अष्टम्यां वा निशामुखे माशभक्तबलिं छागं कृशरान्नं च पायसं मद्यं मीनं शोणितं च दुग्धं मुद्रागुडार्द्रकं बलिं दत्त्वा पठेत् तत्र कुबेरादधिको भवेत् पुरःशरणमेतस्य
सहस्रावृत्तिरुच्यते महाकालसमो भूत्वा यः पठेन्निशि निर्भयः सर्वं हस्तगतं भूयान् नात्र कार्या विचारणा मुक्तकेशो दिशावासः ताम्बूलपूरिताननः कुजवारे मध्यरात्रौ होमं कृत्वा श्मशानके पृथ्वीशाकर्षणं कृत्वा मत्र कार्या विचारणा ब्रह्माण्डगोले देवेशि या काचित् जगति तले समस्ता सिद्धयो देवे वाचकस्य करे स्थिता भस्माभिमन्त्रितं कृत्वा ग्रहस्थे च विलेपयेत् भस्म संलेपनाद्देवे सर्वग्रह विनाशनं वन्द्या पुत्रप्रदं देवे नात्र कार्या विचारणा गोपनीयं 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 प्रयत्नतः स्वयोनिरिव गोप्तव्यं न देयं यस्य कस्यचित् इति श्री महाकाल ककाराद्यष्टोत्तर शतनाम स्तोत्रं सम्पूर्णम्।